अथ नित्यादेव्या ध्यानश्लोकाः। देवीं ध्यायेज्जगद्धात्रीं जपाकुसुमसन्निभां बालभानुप्रतीकाशां शातकुम्भसमप्रभां रक्तवस्त्रपरिधानां सम्पद्विद्यावशङ्करीं नमामि वरदां देवीं कामेशीमभयप्रदाम्। भगरूपां भगमयां दुकूलवसनां शिवां सर्वालङ्कारसंयुक्तां सर्वलोकवशङ्करीं भगोदरीं महादेवीं रक्तोत्पलसम्प्रभां कामेश्वराङ्कनिलयां वन्दे श्रीभगमालिनीम्। पद्मरागमणिप्रख्यां हेमताटङ्कभूषितां रक्तवस्त्रधरां देवीं रक्तमाल्यानुलेपनाम् अञ्जनाञ्चितनेत्रान्तां पद्मपत्रनिभेक्षणां नित्यक्लिन्नां नमस्यामि चतुर्भुजविराजिताम्। शुद्धस्फटिकसङ्काशां पद्मपत्रसमप्रभां मध्याह्नाधित्यसङ्काशां शुभ्रवस्त्रसमन्वितां श्वेतचन्दनलिप्ताङ्गीं शुभ्रमाल्यविभूषितां बिभ्रतीं चिन्मयीं मुद्राम् अक्षमालां च पुस्तकम् सहस्रपत्रकमले समासीनां शुचिस्मितां सर्वविद्याप्रदां देवीं भीरुण्डां प्रणमाम्यहम्। वह्निकोटिप्रतीकाशां सूर्यकोटिसमप्रभां अग्निज्वालासमाकीर्णां सर्वरोगोपहारिणीं कालमृत्युप्रशमनीम् अपमृत्युनिवारिणीं परमायुष्यदां वन्दे नित्यां श्रीवन्निवासिनीम्। तप्तकाञ्चनसङ्काशां कनकाभरणान्वितं हेमताटङ्कसंयुक्तां कस्तूरीतिलकान्वितां हेमचिन्ताकसंयुक्तां पूर्णचन्द्रमुखाम्बुजां पीताम्बरसमोपेतां पुष्पमाल्यविभूषितां मुक्ताहारसमोपेतां मुकुटेन विराजितां महावज्रेश्वरीं वन्दे सर्वैश्वर्यफलप्रदाम्। बालसूर्यप्रतीकाशां बन्धूकप्रसवारुणां विधिविष्णुशिवस्तुत्यां देवगन्धर्वसेवितां रक्तारविन्दसङ्काशां सर्वाभरणभूषितां शिवदूतीं नमस्यामि रत्नसिंहासनस्थिताम्। रक्तारविन्दसङ्काशाम् उद्यत्सूर्यसमप्रभां दधतीमङ्कुशं पाशं बाणं चापं मनोहरं चतुर्भुजां महादेवीम् अप्सरोगणसङ्कुलां नमामि त्वरितां नित्यां भक्तानामभयप्रदम्। अरुणकिरणजालैरञ्जिता शावकाशा विधृतजपवटिका पुस्तकाभीतिहस्ता इतरकरवराढ्या फुल्लकह्लारसंस्था निवसतु हृदि बाला नित्यकल्याणशीला। उद्यत्प्रद्योतननिभां जपाकुसुमसन्निभां हरिचन्दनलिप्ताङ्गीं रक्तमाल्यविभूषितां रत्नाभरणभूषाङ्गीं रक्तवस्त्रसुशोभितां जगदम्बां नमस्यामि
नित्यां श्रीपरमेश्वरीं पञ्चवक्त्रां त्रिनयनाम् अरुणां शुकधारिणीं दशहस्तां लसन्मुक्ता प्रायाभरणमण्डितां नीलमेघसमप्रख्यां धूम्रार्ची सदृशप्रभां नीलपुष्पस्रजोपेतां ध्यायेन्नीलपताकिनीम् उद्यद्दर्कसमप्रभां दाडिमी पुष्पसन्निभां रत्नकङ्कणकेयूर किरीटाङ्गदसंयुतां देवगन्धर्वयोगीश मुनिसिद्धनिषेवितां नमामि विजयां नित्यां सिंहोपरि कृतासनाम् रक्तोत्पलसमप्रख्यां पद्मपत्रनिभीक्षणाम् इक्षुकार्मुकपुष्पौघ पाशाङ्कुशसमन्वितां सुप्रसन्नां शशिमुखीं नानारत्नविभूषितां शुभ्रपद्मासनस्थां तां भजामि सर्वमङ्गलम् अग्निज्वालासमाभाक्षीं नीलवक्त्रां चतुर्भुजां नीलनीरदसङ्काशां नीलकेशीं तनूदरीं खड्गं त्रिशूलं बिभ्राणां वरां साभयमेव च सिंहपृष्ठसमारूढां ध्याये ज्वालाद्यमालिनीम् शुद्धस्फटिकसङ्काशां पलाशकुसुमप्रभां नीलमेघप्रतीकाशां चतुर्हस्तां त्रिलोचनां सर्वालङ्कारसंयुक्तां पुष्पबाणीक्षुचापिनीं पाशाङ्कुशसमोपेतां ध्यायेत् चित्रां महेश्वरीम् आरक्ताभां त्रिनेत्राम् अरुणिमवसनां रत्नताटङ्करम्यां हस्ताम्भोजैः सपाशाङ्कुश मदनधनुसायकैर्विस्फुरन्तीम् आपीनो तुङ्गवक्षोरुहकलश लुट्ठतारहारोज्ज्वलाङ्गीं ध्यायेदम्भोरुहस्ताम् अरुणिमवसनाम् ईश्वरीम् ईश्वराणाम्।